करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्दं वदस्य पत्रस्य पुटेशयानं बालं मुकुन्दं मनसा स्मरामि संहृत्य लोकान् वडपत्रमध्ये शयानमाद्यन्दविहीनरूपम् सर्वेश्वरं सर्वहितावतारं बलं मुकुन्दं मनसा स्मरामिन्दीवरश्यामलकोमलागं निद्रादिदेवार्चितपादपद्मं सन्तानकल्पद्रुममाश्रितानां बलं मुकुन्दं मनसा स्मरामि लम्बाळगं लम्बिदहारयिष्टं शृङ्गारलीलाङ्गुरदन्तपङ्क्तिं बिम्बादरं चारुविशालनेत्रं बलं मुकुन्दं मनसा स्मरामि शिखे निधाया जपयोदीनि बहिर्गतायां व्रजनायिकायाम् भुक्त्वा यदेष्टं कपडेन सुप्तं बालं मुकुन्दं कलिन्दजान्दश्चिरिकाल्यस्य फनाग्ररङ्गे नडनप्रियन्दं तत्पुच्छहस्तं शरबिन्दुवक्त्रं बालं मुकुन्दं मनसा स्मरामि उलूखले बद्धमुदारशौर्यं मुत्तुङ्गयुग्मार्जनभङ्गलीलम् उत्फुल्लपद्मायदचारुनेत्रं बालं मुकुन्दं मनसा स्मरामि आलोक्यमादुर्मुखमादरेण धन्यं पिबन्दं सरसीरुहाक्षम् सचिन्मयं देवमनन्दरूपं बलं मुकुन्दं मनसा स्मरामि एवं मुकुन्दाष्टगमादरेण सकृत्पठेद्यत्सलपदे नित्यं ज्ञानप्रदं पापहरं पवित्रं श्रीयश्च विद्या च यशश्च मुक्तिम्